नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्रयमानिलेभ्यः नमोस्तु चन्द्रार्कमरुद्गणेभ्यः जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जेति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याकृष्टकर्मणः हनूमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। अत्र तृतीये दिने पुनः अहम् उपस्थितोऽस्मि। संस्कृतशौर्यमिति समूहस्य संयोजकः श्री राजकुमार महाभागः तेभ्यः आशीर्वचांसि प्रदीयन्ते सर्वप्रथमम्। एवञ्च अत्र समुपस्थिताः अस्माकम् अन्तेवासिनः शिष्याः छात्राः सदाचार संपन्नाः। अभी तो चल रहा है पर बार बार नेट खराब हो रहा है, वाईफाई अब चल आएगा तो फिर देखें। तत्र अद्य तृतीयः दिवसः मम अध्यापनस्य। अहम् अध्यापयितुम् अत्र समुपस्थितोऽस्मि। अद्य तृतीयः दिवसः यस्मिन् दिवसे अहमद्य समुपस्थितोऽस्मि। भवतां सर्वेषां स्वागतमहं व्याहरामि। पंडित बिहारी लाल शुक्लः, बांके बिहारी लाल शुक्लः एवञ्च अन्येपि सन्ति पंडिताः, राजकुमारः तथा अन्येपि विद्वांसः अत्र सन्नद्धाः सन्ति। प्रत्यक्षरूपेण सम्बद्धाः सन्नद्धाश्च ये विद्वांसः सन्ति तेषां सर्वेषाम् अहं मनसा वचसा च स्वागतं व्याहरामि। अद्य यथाशीघ्रमेव सभातः समागतोऽस्मि। काश्याम् एका सभा आसीत्, यस्यां सभायाम् अहं गतवान् आसम्। तस्याः सभायाः विषयः आसीत् सर्वप्रथमं प्रातिपदिकार्थविचारः, तदनन्तरं काशीमाहात्म्यम् इति विषयद्वयम् आश्रित्य सभायाम् अहम् आसम्। सर्वं तावत् तत्र समाप्य व्याख्यानं च प्रदाय अत्र भूषणसारग्रन्थम् अध्यापयितुं पाठयितुं व्याख्यातुं च अहमत्र उपस्थितोऽस्मि। पौनः पुण्येन भवतां सर्वेषां पारगामिनां विदुषाम् अहं स्वागतं व्याहरामि। गतदिने तत्र मया व्याख्यातं श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। तत्र शिवस्य विष्णोः ऐक्यं प्रतिपादितम्। एवञ्च जगतः उपादानकारणं किम्, इदं जगत् कथं दृश्यमानम्, एतस्मिन् विषये मया बहुधा तत्र दिनद्वयं यावत् प्रपञ्चितम्। अद्य द्वितीयं पद्यं मङ्गलाचरणस्य भूषणसारग्रन्थे द्वितीयं पद्यं वर्तते। अशेषफलदातारं भवाब्धितरणे तरिं शेषार्थलाभार्थं प्रार्थये शेषभूषणम्। पुनः कौण्डभट्टः मङ्गलमाचरति, सः कथयति अहं शेषविभूषणं प्रार्थये। शेषः विभूषणं यस्य तं शेषविभूषणं भगवन्तं शिवम् आहोषित वाहनत्वेन वाहनतया शेषः विभूशेषः गरुणः वाहनत्वेन विष्णोः विभूषणम् एवञ्च पर्यङ्कत्वेन पर्यङ्कतया च शेषः विभूषणं भगवतः विष्णोः। तत्र शेषविभूषणपदेन विष्णोरपि ग्रहणं शिवस्यापि ग्रहणं दक्षिणामूर्तेरपि ग्रहणं। तत्र शेषः पर्यङ्कत्वेन विभूषणं यस्य तं शेषविभूषणं विष्णुं
गुड़िया ऊपर चले जाओ, डिस्टर्ब हो रहा हूं, या उस बड़े कमरे में बंद करो। शेषः विभूषणम, शेषः पर्यंकत्वेन विभूषणम भूषणम यस्य तम शेष विभूषणम, एवं शेषः सर्पः नागः विभूषणम अलंकारः यस्य तम शेष विभूषणम भगवन्तं शिवम भगवन्तं च विष्णुम अर्थद्वयमपि अत्र गृहीतुं शक्यम। तत्र कौंडभट्टः कथयति अहम शेष विभूषणं प्रार्थये, बारंबारम अहम प्रार्थये शेष विभूषणं। किमर्थं प्रार्थये? प्रार्थनायाः प्रयोजनं किमस्ति? यतोहि प्रयोजनम् अनुद्दिश्य मंदोपि न प्रवर्तते इति अस्माकं सिद्धान्तः। तदा अवश्यं यदि कश्चित् जनः कञ्चित् प्रार्थयति तदा अवश्यं तस्य किमपि प्रयोजनं भवति। यतोहि यदा शिष्यः शिष्यत्वेन आगच्छति पठितुं तदा गुरुः अन्यथैव रीत्या पाठयति। यदि मित्रत्वेन आगच्छति तदा तस्य स्वभावः भिन्नः भवति। तद्वदेव अत्रापि अत्र उच्यते यत् किमर्थं कौंडभट्टः शेष विभूषणं प्रार्थयति, तत्र अशेष फलदातारम् इति प्रथम प्रयोजनं वर्तते। अयं शेष विभूषण पदवाच्यः अयं विष्णुः कथं भूतः? अशेष फल प्रदाता वर्तते। अशेष फल प्रदाता यावन्ति फलानि प्रसिद्धानि सन्ति तेषां सर्वेषां फलानां ग्रहणाय अशेष पदस्य उपादानं कार्षणेन फलानां ग्रहणम्। अन्यथा यदि अशेष इत्यस्य पदस्य स्थाने कदाचित् अन्यत् पदं दद्यात् कौंडभट्टः छन्दपूर्त्यर्थं तदा लौकिकानि यानि फलानि प्रथितानि प्रसिद्धानि सन्ति तेषां ग्रहणे सत्यपि मुक्तिरूपं यत् फलं तस्य मन्येहं ग्रहणं न स्यात्। अतः मोक्षरूपमपि फलम् एतत् कुक्षिप्रविष्टं यथा स्यात् तदर्थम् अत्र मंगलपद्ये अशेष पदोपादानं करोति कौंडभट्टः इति गुरुचरणा। अशेष फलस्य विशेषणस्य अशेष फलस्य इदं विशिष्टं व्यावर्त्यं तैः प्रादर्शि। पुनः कथयामि अशेष इति विशेषणस्य प्रयोजनं किमस्ति। अयम् अशेष विशेषणं क्वा दानकर्तरि आहोषित फले अशेषानि यानि फलानि तानि फलानि ददाति यः सः अशेष फल दाता तम अशेष फल दाता। तर्हि अशेष इति विशेषणं फलस्य तत्र फलत्वेन प्रसिद्धानि यान्यपि फलानि सन्ति तेषां सर्वेषां फलानां ग्रहणं स्यात्। मुक्तिरपि फलं वर्तते। जीवानां पुरुषार्थकर्तॄणां जीवानां कृते कानि कानि फलानि सन्ति, कानि कानि प्रयोजनानि सन्ति। तदा लौकिकानि प्रयोजनानि सन्त्येव किन्तु पारलौकिकं प्रयोजनं प्राणिनां कृते मुक्तिः स्वरूपव्यवस्थितिः एव मुक्तिः। एतादृशी मुक्तिः तत्र फलत्वेन गृहीता वर्तते। तर्हि अशेष पदार्थी स्वरूप व्यवस्थिति इत्याकारिका या मुक्ति सापि अशेष पदार्थे कुक्षिप् प्रविष्टा यथा स्यात् तदर्थं फले अशेष इति विशेषणम् उपादत्ते कौंडभट्टः इति गुरुचरणैः कदाचित् अध्यापितमासीत्। अतः अशेष फलदातारं यतोहि प्रवृत्तिं प्रति प्रवृत्तेः यदुद्देश्यं तत्फलम्। यदि कश्चित् पृच्छति फलस्य किं लक्षणं किन्नाम फलम् अशेष फलदातारं संपूर्ण फलदातारं किमपि फलम् अवशिष्टं
नास्ति यत् फलदाने सामर्थ्यं नास्ति कानि कानि फलानि सन्ति तदा अंतिमं पारलौकिकं फलं मोक्षस्वरूपं मुक्तिरेव तस्याः मुक्तेः कुक्षिप् प्रविष्टत्वम् अशेष पदार्थे तदर्थम अशेषित विशेषणम उपादत्ते इत्युक्तम किंतु किन्नाम फलम तदा प्रवृत्ति उद्देश्यं यत् तत्फलम जम उद्देश्य स्माकीना प्रवृत्ति वयं प्रवृत्ताः स्याम वयं प्रवृत्ताः स्मः जम उद्देश्य तदेव फलत्वेन ग्राह्यम् तत्र अस्माकीना प्रवृत्ति यम उद्देश्य भवति तत्फलम यदि कश्चित् स्वर्गं कामयमानः जनः यागादिकं करोति कम उद्देश्य स्वर्गम उद्देश्य तदा तस्य यागादेः यागादिक्रियायाः तस्य प्रयोजनं स्वर्गेव तदवदेव अशेष फलानि उद्देश्य शेष विभूषणं तत्र प्रार्थयति कौण्डभट्टः अतः अवश्यं मुक्तिरूपं यत् फलं वर्तते प्रचाररूपं यत् फलं वर्तते तत्सर्वं फलम् एतद् ग्रन्थप्रवृत्तिं प्रति कारणम् अतः फलपदेन यम् उद्दिश्य प्रवृत्तिः तत्फलं ग्राह्यम् अतः फलस्य इदं लक्षणं तादृशं यत् फलं यत् अशेष पदार्थे संपूर्णेषु फलेषु मुक्तिरूपं फलमपि कुक्षिप् प्रविष्टं तत्सर्वफल दानाय यस्य सामर्थ्यं तादृशं भगवन्तं शेषविभूषणं पर्यङ्कत्वेन शेषः विभूषणं यस्य तं भगवन्तं विष्णुम् एवं शेषः नागः विभूषणम् अलङ्कारः यस्य तं शेषविभूषणं भगवन्तं शिवञ्च अहं प्रार्थये किंच द्वितीयं वाक्यं भवाब्धितरणे तरिम् एतस्मिन् विषये कदाचित् ह्यः मया उक्तमासीत् भव एव अब्धिः भवाब्धिः यथा रामो जामदग्न्यः इत्यत्र यद्यपि न समासः कृष्णसर्पः क्वचिन्नित्यं कृष्णसर्पः कृष्णैव सर्पः यः कृष्णः स एव सर्पः सर्पविशेषः यथा तत्र समासः रूपके अभेदे तदवदेव अत्यन्त अध्यावसाये स्थले रूपकस्य चर्चा आगच्छति भवः एव अब्धिः यथा अब्धिः दुरवगाहो वर्तते तदवदेव अयं भवः अत्यन्तं दुरवगाही अतः दुरवगाहत्वेन उभयोः अत्यन्तम् अभेदाध्यवसाय अतएव रूपकालंकारः यथा समुद्रः अब्धिः समुद्रः सः दुरवगाही तस्य अवगाहनं सर्वथा पारदेशगमनं सर्वथा दुस्सकं नहि कश्चित् जनः दुरवगाहिनः समुद्रस्य अब्धेः पारदेशं गन्तुं शक्नोति तदवदेव अयं भवः वर्तते कदा अस्य आरम्भः अस्य भवस्य आरम्भः कदा समाप्तो भविष्यति कियत्पर्यन्तं वयं गच्छामः आगच्छामः एतत् सर्वं प्रचलिष्यति अतएव अयं भवः सर्वथा दुरवगाही वर्तते दुरवगाहिनः भवस्य अब्धिरेव तत्स्वरूपमेव न कश्चन भेदः उभयोः रूपकत्वेन तत्स्वरूपत्वेन दुरवगाहित्वेन साम्यम् अत्यन्तं साम्यम् अतः उभयोर्मध्ये भव अब्धि इति अनयोः पदार्थयोर्मध्ये तत्र अभेदाध्यवसाय यथा अयज्ञदत्ते कश्चित् यज्ञदत्तः नास्ति अयज्ञदत्तः किंतु अयज्ञदत्तेपि देवदत्तोऽयम् इति अभेदाध्यवसायो दर्श्यते कश्चित् यज्ञदत्तः नास्ति यज्ञदत्त भिन्नः अयज्ञदत्तः किंतु अयज्ञदत्ते
अयं देवदत्तोऽयम् इत्याकारक अभेद बुद्धि यथा भवति तदवदेव अयम् अब्धिः न भवः अयं च भवः नायमब्धिः तथापि उभयोः पदार्थयोः अत्यंत वैलक्षण्येऽपि भेदेऽपि तत्र अत्यन्तम् अभेदाध्यवसायः अत्र आरोप्यते। अभेदाध्यवसायः क्रियते। अतएव तत्र तच्छरूपत्वं रूपकस्य बोध्यमिति, रूपकस्य बोधः तत्र भवति। एवञ्च भवाब्धि तरणे तरिं भवेव अब्धिः भवाब्धिः इति विशेषणं विशेषेण बहुलं सूत्रेण समासः। किंच प्रायः सर्वास्वपि टीकासु विशेषणं विशेषेण बहुलम् इति सूत्रेण प्राप्तस्यास्य समासस्य चर्चा कृता वर्तते सर्वास्वपि टीकासु। किंतु दर्पणकारः अतिरिक्तमपि वदति। अतएव दर्पणम् अत्यन्तं प्रामाणिकं वर्तते। प्रायः समग्रमपि दर्पणं गुरुचरणैः अध्यापितं। न्यायवासनया दर्पणटीका वर्तते। न्यायस्य अनेके सिद्धान्ताः दर्पणटीकायां सन्ति। अतः न्यायज्ञानम् अपेक्षितमस्ति दर्पणज्ञाने। न्यायमन्तरा दर्पणस्य सम्यक्तया अनुभवः भवितुं नार्हति। अतएव दर्पणकारः कथयति भव एव अब्धिः इति अयं समासः सर्वथा प्रसिद्धः। विशेषणं विशेषेण बहुलम् इति सूत्रेण समासः अत्यन्तं प्रसिद्धः अगतिगतिः। किन्तु अन्यः अपि समासः स च कः भव अब्धिरिव पुरुषो व्याघ्रः इव यथा उपमितं व्याघ्रादिभिः व्याघ्रादेः आकृतिगणत्वेन उपमितं व्याघ्रादिभिः सामान्य प्रयोगे इति सूत्रेण यथा तत्र पुरुषो व्याघ्रः इव यथा अत्र समासः तदवद अत्रापि भवः अब्धिरिव एवं भूते विग्रहे पुरुषो व्याघ्रः इव इतिवत् यथा तत्र समासः तदवद अत्रापि समासः उपमितम् इति सूत्रेण समासो भविष्यति इति अन्या सरणिः वर्तते दर्पणकारस्य। एवं भूतः यः भवाब्धिः तस्य तरणे इति पारदेशगमनम् एतद्देशात् अन्तिमः यः देशः तद्देशगमनं यद्भवति तत् तरणं भवति। तर्हि तरणं नाम पारदेशगमनं तस्मिन् तरणे पारदेशगमने एतत् पारानन्तरम् एतद् स्थानानन्तरम् अन्तिमे स्थाने यदि अस्माभिः गम्यते तदा तरणं भवति। समुद्रस्य नद्यास्तरणं भवति। एतत् तटात् पारदेश संबंधी यत् तटं तत्तटपर्यन्त गमनमेव तत्र तरणमस्ति। अतः भवाब्धेः तरणं पारदेशगमनं भवाब्धितरणं तस्मिन् भवाब्धितरणे। तर्हि पारदेशगमने भव एव अब्धिः एवं भूतः यः तस्य पारदेशगमने तर्हि कः वर्तते साधनं किमस्ति। यथा समुद्रस्य पारदेशगमने नद्याः पारदेशगमने गंगायाः पारदेशगमने तर्हि वर्तते नौका वर्तते साधनं वर्तते नौका इति तदवदेव अत्र पारदेशगमने भवस्य पारदेशगमने तर्हि तत्र साधनं भगवान् विष्णुः भगवान् शिवः। अतः भवाब्धितरणे तरिं शेषविभूषणं सम्पूर्णफलप्रदातारं भगवन्तं शिवं विष्णुं च अहं प्रार्थये। किमर्थं शेषार्थलाभार्थ अयमस्ति अस्माकं स्वार्थः प्रयोजनं। किमर्थं प्रार्थये तदा कथयति शेषस्य शेषः कः भगवान् पतञ्जलिः शेषावतारः शेषांसत्वं भगवतः पतञ्जलेः
शेषांसत्वं गृहीत्वैव प्रादुर्बभूव भगवान पतंजलि। अतः यतः शेषांसत्वं विष्णोः अंशत्वं गृहीत्वैव आत्मानं प्रकटयामास भगवान पतंजलि। अतएव भगवान पतंजलि शेषावतार। तरी शेषस्य भगवतः पतंजलेः जे अशेषार्थाः सन्ति, संपूर्णाः सिद्धान्ताः सन्ति, व्याकरण विषयकाः, पूर्व पक्ष खंडन पुरस्सरम् पतंजलेः यावन्तोपि सिद्धान्ताः, शाब्दिक सिद्धान्ताः निश्चिताः व्यवस्थिताः सन्ति, तेषां समेषां सिद्धान्तानां लाभार्थं प्राप्त्यर्थम् अत्र किम् अहं करोमि नागेश कौण्डभट्टः कथयति अहं भगवन्तं शेषविभूषणं विष्णुं शिवञ्च अहं प्रार्थये प्रार्थनां करोमि इति अशेषफलदातारं भवाब्धितरणेतरिं शेषाशेषार्थलाभार्थं प्रार्थये शेषभूषणम् इति द्वितीयं पद्यम्। एकस्य प्रथमस्य पद्यस्य श्रीलक्ष्मीरमणं नौमि, द्वितीयं पद्यम् अशेषफलदातारं भवाब्धितरणेतरिं शेषाशेषार्थलाभार्थं प्रार्थये शेषभूषणम्। तृतीयं पद्यं दृष्ट्वा अनुमीयते स्माभिः सर्वैः शाब्दिकैः यत् तदानीं काले शाब्दिकाः ये भवन्ति स्म ते पद्य निर्माणे अत्यन्तं पटवः भवन्ति स्म। इदानीं शाब्दिकाः सन्ति ते पद्य निर्माणे पटवः न सन्ति, केवलं शब्द योजनां कुर्वन्ति। किन्तु तदानीं काले ये शाब्दिकाः भवन्ति स्म तेषां पद्य निर्माण पटुता कीदृशी आसीत् इति पद्य श्रवणेनैव भवन्तः अवगच्छन्तु। अनुमीयतां सर्वैः। कौण्डभट्टः कथयति पाणिन्यादि मुनीन् प्रणम्य पितरं रंगोजिभट्टाभिदं कीदृशं पद्यं करोति। अनुष्टुप् छन्दः परित्यज्य अन्यत् छन्दः गृह्णाति कौण्डभट्टः। सः कथयति पाणिन्यादि मुनीन् प्रणम्य पितरं रंगोजिभट्टाभिदं द्वैतध्वान्त निवारणादि फलिकां पुंभाववाग्देवतां ढुंढिं गौतम जैमनीय वचन व्याख्यातभिर्दूषितान् सिद्धान्तानुपपत्तिभिः प्रकटये तेषां वचो दूषये। कीदृशी शैली वर्तते, कीदृशः प्रभावः वर्तते शाब्दिकानां पद्य निर्माणे, कीदृशी च पटुता वर्तते पद्य निर्माणे इति पद्य पठनेनैव पद्यार्थकरणेनैव इदानीं पाण्डित्यम् अस्माभिः अवलोक्यते। कौण्डभट्टः कथयति तृतीये पद्ये प्रथमे पद्ये नमस्कारात्मकं मंगलाचरणं, द्वितीयं पद्यं प्रार्थना आशीर्वादात्मकं च मंगलाचरणं, तृतीये पद्ये वस्तु निर्देशात्मकं च मंगलाचरणं। त्रीणि पद्यानि तैः मंगलाचरणे विहितानि। अग्रिममपि पद्यं नत्वा गणेशपादाब्जं तत्रापि विषयवस्तुनः निर्देशो वर्तते। तर्हि चत्वारि पद्यानि तैः निर्मितानि। प्रथमे पद्ये नमस्करोति, द्वितीये पद्ये प्रार्थयति आशीर्वचांसि प्राप्त्यर्थं, तृतीये पद्ये विषय तत्त्वं निर्दिशति, चतुर्थे पद्ये प्रतिपाद्यं विषयं विनिर्दिशति। उसको मना कर दो। तर्हि चत्वारि पद्यानि अत्र आगतानि सन्ति। तृतीयं पद्यमिदानीम् अहं व्याचष्टे। पाणिन्यादि मुनीन् प्रणम्य पितरं। कौण्डभट्टः कथयति
शेष विभूषणम प्रणम्य भगवान पाणिनि भगवान पतंजलि एवंच बररुचि इति त्रयः मुनयः शाब्दिक संप्रदाय आसन अतएव मुनित्रयं नमस्कृत्य इति सर्वैः उच्यते। तर्हि पाणिनिः कात्य पतंजलिः एवं यस्य कात्यायनी उच्यते सः बररुचिः। एवं रीत्या वार्तिककारः वाक्यकारः तर्हि पाणिनिं मुनिं च प्रणम्य पतंजलिं च प्रणम्य कात्यायनं वार्तिककारं च प्रणम्य इति पाणिन्यादिति आदिना ग्राह्यं। तत्र पाणिन्यादि मुनीन् प्रणम्य पाणिनिं प्रणमति पतंजलिं च प्रणमति किंच बररुचिं प्रणमति कः कौण्डभट्टः। एवंच यदि पाणिन्यादि मुनीन् प्रणम्य पितुः परित्यागः कैश्चित् क्रियते विद्वद्भिः तदा तत्रापि समीचीनत्वं न भवति। यतो हि जीवने मात्र पितृ चरणानां महान् उपकारः तयोः स्त्रीचरणानाम् अत्यन्तम् उपकारो वर्तते। यदि तेषां संस्मरणम् अस्माभिः न क्रियते तदा तत्रापि अस्माकं कल्याणं भवितुं नार्हति। यदि पूर्वजानां स्मरणं वारं वारं जीवने क्रियते सदाचरणं च क्रियते तदा अवश्यं पूर्वजाः प्रसीदन्ति आशीर्वचांसि च अस्मभ्यं प्रदीयन्ते तैः। अतएव कौण्डभट्टः कथयति जे अस्माकम् एतत् शास्त्र प्रवर्तकाः त्रयः मुनयः सन्ति तान् मुनीन् प्रणम्य भगवान् पाणिनिः सामान्य जनः नासीत् मया वारं वारं कथ्यते सः साक्षात् शिवावतारः। अतएव सः वारं वारं कथयति शुचावकाशे दर्भपवित्रपाणिः कः भविष्यति एतस्मिन् काले एवं भूतः। एवमेव भगवान् पतंजलिः शेषांशं गृहीत्वा भगवद्रूपेण आत्मानं प्रकटयामास। एवं भूतः भगवान् पतंजलिः अस्ति तान् च प्रणम्य। एवं वार्तिककारस्यापि अत्यन्तम् उपकारः अस्माकं शाब्दिकानां जीवने। अतः बररुचिं कात्यायनं च प्रणम्य किंच रंगोजी भट्टाभिदं पितरं पितुर्नाम रंगोजी भट्टः रंगोजी भट्टस्य पुत्रस्य नाम कौण्डभट्टः। कीदृश नाम परंपरापि कीदृशी भवति स्म तदानीं काले न हि कस्यचित् पुत्रस्य नाम इंटु पिंटु चिंटु इति। पुत्रस्य नाम कौण्डभट्टः पितुर्नाम रंगोजी भट्टः पितृव्यस्य नाम भट्टोजी दीक्षितः। तर्हि रंगोजी भट्टाभिधम रंगोजी भट्टः अभिधीयते अभिदधाति च। रंगोजी भट्ट इति नाम अभिधम नाम यस्य तं रंगोजी भट्टाभिधम। रंगोजी भट्ट इति नाम्ना येषां व्यवहारो भवति एवं भूताः मत पितृचरणाः सन्ति तं पितरम् अहं प्रणम्य। किंच कीदृशः अस्मत् पितृचरणाः कीदृशाः सन्ति अतः पितरं विसनष्टि। कौण्डभट्टः अनेकानि विशेषणानि पितुः कृते इदानीं कौण्डभट्टः विशेषणानि ददाति। एवंच पितरं वारं वारं विसनष्टि। सः कथयति कथं भूतः रंगोजी भट्टः तदा पुंभाव वाग्देवतां
साक्षात बागदेवता अवतार, बागदेवता पुंसस्वरूपम प्राप्तवती, स्त्रिय स्वरूपम प्राप्तवती सती अपि बागदेवता इदानीं पुंसः भावः स्वरूपम प्राप्तवती वर्तते। साक्षात एवं भूताः बागदेवता अवताराः सन्ति। अतएव पुंसः भावो यस्याः भावः स्वरूपम, पुंसः भावः स्वरूपम यस्याः बागदेवताया सा पुंभावा, पुंभावा चासौ बागदेवता, पुंभाव बागदेवता ताम पुंभाव बागदेवताम। बागदेवता स्वकीयम स्त्री भावम परित्यज्य पुंभावम आधत्ते। साक्षात बागदेवता स्वरूपः पिता, तादृशं पितरम बागदेवता स्वरूपम पितरम, साक्षात सरस्वती स्वरूपम च पितरम प्रणम्य पितुः इदं विशेषणम। एवंच बागदेवता बागदेवतां पितरम कथम भूतः बागदेवता संपन्न पितरः सन्ति, अन्यदपि विशेषणं तावत् तैः उपादीयते द्वैतध्वान्त निवारणादि फलिकां बागदेवतां। द्वैतमेव द्वैतमेव ध्वान्तम, यद्वैतम तदेव ध्वान्तम, द्वैतध्वान्तम। द्वैतम द्वाभ्यां प्रकाराभ्यां इतम ज्ञातम यत्तद्वैतम। यस्मिन् ज्ञाने द्वौ प्रकारौ वर्तेते, अस्ति नास्ति वा, अस्थाणुः अस्ति न वा, पुरुषः अस्ति न वा, अस्थाणुर्वा पुरुषो वा, एतद् ज्ञानं द्वैतं वर्तते। तत्र स्थाणुः तदभावः, पुरुषः तदभावः। चत्वारः कल्पाः भवन्ति द्वैते। स्थाणुर्वा पुरुषो वा तर्हि स्थाणुरस्ति न वा इति अत्रापि द्वौ कल्पौ, पुरुषः अस्ति न वा अत्रापि द्वौ कल्पौ। तर्हि चतुष्कोट्यात्मकं यद् ज्ञानं तदेव ज्ञानम् इदानीं द्वैतपदेन बोध्यम्। यस्य सारतत्वं स्थाणुर्वा पुरुषो वा अत्र द्वैतं भाति। तर्हि संशयात्मकं ज्ञानं द्वैतं संशयः, विरुद्ध कोटिद्वयावगाहि ज्ञानं यत् तद्वैतं। तादृशं यद्वैतं द्वैतं तदेव ध्वान्तं तमः, तदेव तमः वर्तते, द्वैतमेव तमः। तादृशस्य तमस्वरूपस्य द्वैतस्य निवारणम् एव फलं यस्याः बागदेवतायाः पितुः तम द्वैतध्वान्त निवारणादि फलिकाम। द्वैतमेव ध्वान्तम, ध्वान्तन्नाम तमः, तस्य निवारणादि फलं यस्याः बागदेवतायाः सा बागदेवता द्वैतध्वान्त निवारणादि फलिका ताम द्वैतध्वान्त निवारणादि फलिकां पुंभाव बागदेवतां। पुंसः भावो यस्याः सा पुंभावा, पुंभावा चासौ बागदेवता, पुंभाव बागदेवता ताम पुंभाव बागदेवतां। बागदेवता पुंसस्वरूपा इदानीं पितृत्वेन आगता। यतो हि पिता पुरुषः पुमानस्तति, सा पुमान् बागदेवता स्वरूपः, तस्मात् बागदेवता एव पुरुषरूपेण आगता अस्ति। तादृशं पितरं च अहं प्रणम्य किंच ढुंढिं च प्रणम्य। अग्रे कथयति ढुंढिं, ढुंढति काश्यां यः सः ढुंढी, कः किं करोति एतद् अन्वेषणं न हि भगवतः विश्वनाथस्य न वा अन्नपूर्णायाः न वा कालभैरवस्य न वा अन्यस्य कस्यचित् देवस्य एतत् कार्यं वर्तते ढुंढी इत्यस्य।
गणेशस्य इदं कार्यम काश्यां प्राणी किं किं करोति सदाचरति नवाचरति नो चेत भैरवी यातनां भोक्तुं सः इदानीं सज्जीभूय काश्यां तिष्ठेत् अवश्यं तत्र यातना तस्य भविष्यत्येव न कश्चन संदेहः। यह दुराचरणं करोति अन्यथा आचरति तस्य कृते धर्मशास्त्रे अस्ति व्यवस्था काश्याम एवं करोति यदि एकम अपि अक्षरम कमपि कश्चित् पाठयति तम कश्चित् न अभिवदति तदा धर्मशास्त्रे लिखितं शतवारं कुक्कुटावतारं गृह्णाति तदनन्तरं चाण्डाल योनिं प्राप्नोति। एतादृशी व्यवस्था अस्ति धर्मशास्त्रे। अतः अत्यन्तं सावधानाः भवेयुः। कदाचिदपि एतदाचरणं नास्माभिः करणीयम् अन्यथा महती यातना भविष्यति। अतः तत् ढुण्ढिति गणेशः तस्यापि इयं व्युत्पत्तिः अन्वेषणकर्ता ढुण्ढिः तं ढुण्ढिं गणेशं प्रणम्य एवंच गौतम जैमनीय वचन व्याख्यातृभिः गौतम वचनस्य व्याख्याकाराः जैमनीय वचनस्यापि व्याख्याकाराः अनेके भवन्ति। तैः व्याख्याकृतभिः व्याख्यातृभिः अस्माकं ये सिद्धान्ताः सन्ति तान् सिद्धान्तान् दूषितवन्तः ये फोन आ रहा है उनका तो मना कर दो, श्रीवास्तव जी कांटी को मना करो। तान सिद्धांतान दूषितवन्तः व्याख्याकाराः जैमनीय वचन व्याख्याकाराः गौतम वचन व्याख्याकाराः ये भवन्ति काले काले पर्जन्यः इतिवत् ये व्याख्याकाराः एवं भूताः जैमिनी गौतम वचन व्याख्याकाराः भवन्ति ते व्याख्याकाराः अस्मत् सिद्धान्तान् दूषितवन्तः केन प्रमाणेन उपपत्तिभिः बाधकयुक्तिभिः बाधकयुक्तयः तैः उद्भाविताः। उपपत्तिर्नाम साधक बाधक युक्तेर्नाम उपपत्तिति। उपपत्तौ बाधिकापि युक्तिः भवति साधिकापि युक्तिः भवति। तर्हि बाधकयुक्तिभिः दूषितवन्तः अस्मत् सिद्धान्तान् के दूषितवन्तः गौतम वचन व्याख्याकाराः जैमिनी वचन व्याख्याकाराः ये काले काले भवन्ति ते व्याख्याकाराः उपपत्तिभिः बाधकयुक्तिभिः अस्मत् सिद्धान्तान् सदा दूषितवन्तः। तेषां वचनानि साधकयुक्तिभिः अहं दूषये। गौतम जैमनीय वचन व्याख्याकाराः ये भवन्ति तेषां यानि वचनानि सन्ति तेषां वचनानां दूषणं तेषां वचनानां खण्डनम् उपपत्तिभिः साधकयुक्तिभिः तत्र कौण्डभट्टेन क्रियते। अतः गौतम जैमनीय वचन व्याख्यातृभिः दूषितान् जे अस्मत् सिद्धान्तान् तान् उपपत्तिभिः साधकयुक्तिभिः अहं प्रकटये। कौण्डभट्टः कथयति अहं सिद्धान्तान् वैयाकरण सिद्धान्तान् अस्मिन् ग्रन्थे प्रकटये। जे सिद्धान्ताः गौतम जैमिनी वचन व्याख्याकृतभिः दूषिताः सन्ति तान् दूषितानपि सिद्धान्तान् उपपत्तिभिः साधकयुक्तिभिः अहं प्रकटये। एवञ्च बाधकयुक्तिभिः तेषां व्याख्यात्रीणां वचः अहं दूषये। कीदृशं वैशिष्ट्यं प्रतिपादितं कौण्डभट्टेन। तर्हि ढुण्ढिं प्रणम्य पाणिन्यादिमुनीन् प्रणम्य रङ्गोजी भट्ट अभिधम्य यस्य तं रङ्गोजी भट्टा
रंगोजी भट्टः अभिधा यस्य तम रंगोजी भट्टाभिधम एतन्नामानं पितरम कथम भूतम पुंभाव वाग्देवता स्वरूपम द्वैतध्वांत निवारणादि फलिकाम पुंभाव वाग्देवता रूपम पितरम प्रणम्य ढुंढिंच प्रणम्य एवंच गौतम जैमनीय वचन व्याख्यात्रभिः दूषितान यान अस्माकं सिद्धांतान तान सिद्धांतान उपपत्तिभिः साधक युक्तिभिः अहम प्रकटये एवं तेषांच व्याख्यात्रीणां वचः वचनानि वचांसि अहम दूषये इति एतस्य पद्यस्य व्याख्यानं विधाय कौण्डभट्टः विषयम् उपस्थापितवान्। गौतम जैमनीय वचन व्याख्यातभिर्दूषितान् सिद्धान्तान् अहम् अत्र प्रकटये एतद् वाक्येन इदम् आगतं यत् अस्माभिः यत्र ग्रन्थे किं किं करणीयं भूषणसारी न्याय सिद्धांतानां खंडनम तेषां वचः दूषये मीमांसक सिद्धांतानां च खंडनम अस्माकम् अभिप्रेतं वर्तते इति कौण्डभट्टेन महता वैदुष्येण महता पाण्डित्येन एतत् सर्वं प्रादर्शि। किंच अग्रिमे मंगलाचरणे अग्रिमं मंगलाचरणं क्वचिन्नास्ति क्वचिदस्ति। अतएव त्रीणि पद्यानि प्रायः प्राचीनेषु पुस्तकेषु उपलभ्यन्ते किंतु नूतनेषु पुस्तकेषु ग्रंथेषु चतुर्थमपि पद्यं यदि उपलभ्यते तदा तस्यापि व्याख्यानं मया अनुष्ठीयते। तत्र नत्वा गणेशपादाब्जं गुरूनथ सरस्वती गणेशस्य यद्यपि नमस्कारः संजातः लुण्डिं प्रणम्य तत्रापि अतएव अयं श्लोकः आक्षिप्तः क्वचित् वर्तते। अतः प्राचीनतनेषु पुस्तकेषु अयं श्लोकः बहुषु प्राचीनतनेषु पुस्तकेषु नोपलभ्यते। कतिपय एव ग्रन्थेषु इदं पद्यं समुपलभ्यते यतो हि पुनरावृत्तिः यत्र पद्ये भवति। कौण्डभट्टः स्वकीयं नाम गृह्णाति पुस्तकस्य ग्रन्थस्य नाम गृह्णाति अहं वैयाकरणभूषणं कुर्वे इत्यपि कौण्डभट्टः कथयति सर्वं प्रतिजानीति। नत्वा गणेशपादाब्जम् अहं नत्वा सरस्वतीम् अथ च गुरून् नत्वा वैयाकरणभूषण नामकं ग्रंथरत्नम् अहं कौण्डभट्टः कुर्वे इति तैः प्रतिज्ञातम्। अतएव प्रारीप्सित प्रतिबंधकोपशमनाय प्रारीप्सितम् अहं भवन्तं सूचयामि सर्वानपि भवतः सूचयामि सर्वान्नपि भवतः प्रारीप्सित इति कथं सिद्ध्यति कः धातुः कः प्रत्ययः यदि भवन्तः वैयाकरणाः सन्ति भवितुम् इच्छन्ति तदा अवश्यम् अन्वेष्टव्यं प्रारीप्सित इति कथं सिद्ध्यति। तर्हि प्रारीप्सित यदा सनन्त प्रकरणे वयं गच्छामः तत्र अवश्यं दृष्ट्वा आगन्तव्यं तदैव अहं किमपि कथयिष्यामि। प्रारीप्सित प्रतिबन्धकोपशमनाय यच्च प्रारीप्सितं वर्तते तस्य कश्चन भवति प्रतिबंधकः। प्रारीप्सितं मनः ईप्सितं अभीप्सितं न सिद्ध्यति प्रतिबंधकत्वात्। अतः समागतस्यास्य प्रतिबंधकस्य उपशमनाय कृतं श्री फणीय स्मरण रूपम मंगलम। फणीय स्मरण रूपम शेष विभूषणम इत्यादि रीत्या अस्मरणात्मकम नमस्कारात्मकम मंगलम यत् शिष्य शिक्षार्थम च शिष्य शिक्षायै शिष्य शिक्षार्थम यद मंगलम अस्मिन् ग्रंथे ग्रंथ घटकतया निबधनन यद अस्माभिः कर्तव्यं विवक्षितं किं करणीयं तत्सर्वम् इदानीं कौण्डभट्टः अग्रिमायां कारिकायां प्रतिजानीते प्रतिज्ञां करोति।
यथा अस्माभिः प्रतिज्ञायते विष्णुः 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 इत्यादि रीत्या तदवदेव कौण्डभट्टः समग्रेऽपि भूषणसारग्रन्थे चिकीर्षितं किमस्तीति तत्सर्वम् आदौ चिकीर्षितं प्रतिपादयितुम् उपस्थापयितुं कौण्डभट्टः प्रतिजानीते प्रतिज्ञां करोति। फणिभाषित भाष्याब्धः भाष्याब्धे स्वकीयम् औदार्यमपि वर्णयति। कीदृशम् औदार्यम्? इदानीं कश्चित् जनः पंडितः कस्माच्चित् स्थानात् पुस्तकात् ग्रन्थात् किमपि गृह्णाति तदा उद्धरति तदा न लिखति कस्मात् स्थानात् गृहीतम् सः कथयति स्वकीय चिन्तनं चिन्तनं कस्यचित् अन्यस्य विदुषः अन्यस्य पंडितस्य यः खलु सदाचार संपन्नः आसीत् अयं तु दुराचार संपन्नः स्तेय कर्मणा अनेन संगृहीतः तथापि न क्वचित् समुद्घोषयति कस्माद् स्थानात् मया संगृहीतम्। किन्तु कौण्डभट्टः अत्यन्तम् औदार्य भावनया प्रतिपादयति। फणि भाषित भाष्याब्धे फणिना भाषितं यद्भाष्यं स एव अब्धिः तस्मात् शब्द कौस्तुभ नामकः कश्चित् मणि विशेषः उद्धृतः। अस्माभिः कः उद्धृतः? समुद्र मंथने कौस्तुभ मणिः अत्र कः शब्द कौस्तुभः। मम पुत्रस्य नामपि कौस्तुभः। अस्माकम् एकैव पुत्रः एकेव पुत्रः तस्य किन्नाम अस्ति? कौस्तुभ मणि पाण्डेयः। यतो हि तस्य अस्मरणं सदैव स्यात् रत्नस्य तदर्थम् एवं भूतं नाम अपि मया कृतं। तर्हि फणिना भाषितं यत् भाष्यं तदे स एव अब्धिः तदेव अब्धिः तस्मात् अब्धेः शब्द कौस्तुभः इति उद्धृतः। तस्मिन्नेव शब्द कौस्तुभे ये सिद्धान्ताः निर्णीताः सन्ति ते एव सिद्धान्ताः अस्माभिः यत्र संक्षेपेण कथ्यन्ते। कीदृशम् औदार्यं कौण्डभट्टस्य वर्तते। ये सिद्धान्ताः इदानीं निश्चिताः तत्र तत्र निर्णीत एव अर्थः तत्र अर्थः निर्णीतः निर्णीतस्यैव अर्थस्य संक्षेपेण अस्माभिः प्रतिपाद्यते। अनेन किम् आगच्छति? अनेन आगच्छति अस्य ग्रन्थस्य उपजीव्यम् अत्यन्तं प्रामाणिकं वर्तते। यं गृहीत्वा यथा महाभारतं गृहीत्वा कालिदासः किमपि लिखति उपजीव्यम् अत्यन्तं प्रामाणिकं चेत् तदा ग्राह्यम्। अतएव कथयति उद्धृतः केन? अस्माभिः कौण्डभट्टेन। भाष्याब्धेः कस्माद् उद्धृतः? भाष्याब्धेः कः उद्धृतः? शब्द कौस्तुभः इति। तर्हि भाष्याब्धेः शब्द कौस्तुभः उद्धृतः अस्माभिः इति कथनस्य तात्पर्यं किमस्ति? तदा कथनस्य इदं तात्पर्यं शब्द कौस्तुभोक्तानाम् अर्थानाम् आधुनिकत्वं नास्ति। शब्द कौस्तुभे ये केचन सिद्धान्ताः सन्ति ते सिद्धान्ताः कुतः समायाताः? फणिभाषित भाष्याब्धे समायाताः। अतः तत्रापि सिद्धान्ताः आधुनिकाः न सन्तीति। अतः आधुनिकोत्प्रेक्षितत्वं निरासाय एतत् सर्वं प्रतिपादितं कौण्डभट्टेन। अन्यथा यदि शब्द कौस्तुभः अप्रामाणिकः स्यात् तदा तन्मूलकस्य ग्रन्थस्यास्य अप्रामाणिकत्वम् आगच्छेत्। सः ग्रन्थः आधुनिकः अयमपि आधुनिकः न ग्राह्यः एतादृशी स्थितिः स्यात्। अस्माकम् एका शिष्या अस्ति राधा नाम्नी ब्लेण्डेर्मान् इति। इदानीम् अमेरिका नगरे वसति। यदा सा पठितवती अत्र मम सन्निधौ तदा आधुनिकः कः एतस्मिन् विषये पाण्डुचेर्याम् एकं निबन्धं सा लिखितवती
तत्र उपस्थापितवती। अतः आधुनिकः कः भवति? अधुना भवति इति आधुनिकः, सर्वेपि अधुना भवन्ति। अतः आधुनिकत्वं यदि किंचित सापेक्ष वर्तते। अतः शब्दकौस्तुभोक्तानाम् अर्थानाम् आधुनिकत्वं न स्यात्, तदर्थम् अत्र फणिभाषित भाष्याब्धे शब्दकौस्तुभः उद्धृतः इति वाक्यं कौण्डभट्टेन अत्र उक्तम्। अन्यथा यदि शब्दकौस्तुभः आधुनिकः तदा तम उपजीव्य जायमानः अयं ग्रन्थः अपि आधुनिकः सर्वथा अनुपदेयत्वापत्तेः ग्रन्थस्यास्य। अतः आधुनिकोत्प्रेक्षितत्वौ असारत्वापत्तिः अत्र स्यात्। अतः पाणिनीय सिद्धान्तानां सर्वथा अनुपदेयत्वापत्तेः। अतः तत्र निर्णीत इत्युक्तिः इतोप्यधिकम्, तत्र निर्णीत एवार्थः इति कथनस्य अभिप्रायः। यदि इतोप्यधिकाः यदि भवन्तः ज्ञातुम् इच्छन्ति, एतद् आधिक्यमपि ज्ञातुम् इच्छन्ति भवन्तः, तदा शब्दकौस्तुभेपि तत्र दृष्टिः देया। शब्दकौस्तुभोऽपि ग्रन्थस्माभिः द्रष्टव्यः। यदि इतः अधिकं किमपि ज्ञातुम् इष्यते चेत् तदा तत् शब्दकौस्तुभ नामकः ग्रन्थः अवश्यमस्माभिः द्रष्टव्यः। एतत् सर्वम् एतत् पर्यन्तं कौण्डभट्टेन अद्य प्रतिपादितं। विशेषतः विषयवस्तुनः यः निर्देशः आसीत् तस्य निर्देशस्य चर्चा अस्माभिः कृता। अग्रिमे मन्येऽहं दिनत्रयं यावदेव समयः दत्तः आसीत् राजकुमार महोदयेभ्यः संस्कृतशौर्यमिति समूहस्य कृते। सोमवासरः, भौमवासरः, बुधवासरः, वासरत्रयम् आसम्। दिनत्रयम् अद्यैव व्यतीतं, किन्तु विचारयामि यदि भवतां सर्वेषाम् अस्ति